एकोनविंशदशकं दशकं 19 भूम्या दुःखम्। पुराधरा दुर्जनभारदीना समं सुरभ्या विबुधैश्च देवी विधिं समीत्य स्वदशामुवाच स चानयत् क्षीरपयोनिधिं तान्। स्तुतो हरेः पद्मभवेन सर्वं ज्ञात्वाखिलान् साञ्जिलबन्धमाह। ब्रह्मन् सुरा नैव वयं स्वतन्त्रा दैवं बलीयः किमहं करोमि। दैवेन नीतः खलु मत्स्य कूर्म कोलादिजन्मान्यवशोऽहमाप्तः। नृसिंहभावादतिभीकरत्वं हयाननात्वात् परिहास्यतां च। जातः पुनर्दाशरथिश्च दुःखात् दुःखं गतोऽहं विपिनान्तचारी। राज्यं च नष्टं दयिता हृता मे पिता मृतोः प्लवगाः सहायाः। कृत्वा रणं भीममरिं निहत्य पत्नी च राज्यं च पुनर्गृहीत्वा दुष्टापवादेन पतिव्रतां तां विहाय दुर्यशसाभिषिक्तः। यदि स्वतन्त्रोऽस्मि ममैव मार्तिः न स्याद्वयं कर्मकलापबद्धाः। सदापि मायावशगास्ततोऽत्र मायाधिनाथां शरणं व्रजामः। इति रीतैर्भक्तिविनम्रशीर्षैः निमीलिताक्षैर्विबुधैः स्मृता त्वं। प्रभातसन्ध्ये जपासुमाङ्गी तमोनिहन्त्री च पुरस्थिताथ। जाने दशाम्बो वसुदेवपुत्रो भूत्वा हरे दुष्टजनानिहन्ता। तदर्थशक्तिरहमस्य दद्याम् अंशेन ज्यायेय च नन्दपुत्री। यूयं च साहाय्यममुष्य कर्तुम् अंशेन देवा दयिता समेताः। जायेध्वमूर्व्यां जगतोऽस्तु भद्रम् एवं विनिर्दिश्यतरो दधाथ। विचित्रदुष्टासुरभावभार निपीडितं मे हृदयं महेशी। अत्रावतीर्य दमपाकुरु त्वं माता हि मे ते वरदे नमोऽस्तु। ॐ श्रीमात्रे नमः।